ಕಸ್ತೂರಿ ತಿಲಕಂತಿ ಭಾಲಫಲಕೆ ದೇವ್ಯಾ ಮುಖಾಂಭೋರುಕೆ ರೋಲಂಬಂತಿ ತಮಾಲ ನೀಲ ಮುಕುಲೋತ್ತಂಸಂತಿ ಮೌಲಾವಪಿ ಯಾಃ ಕರ್ಣೇ ವಿಕಚೋತ್ಪಲಂತಿ ಕುಚಯೋ ಕಾಲಾ ಗುರುಸ್ಥಾಸಂತಿ ಪ್ರಥಯಂತು ತಾಸ್ತವ ಶಿವಂ ಶ್ರೀಕಂಠಕಂಠತ್ವಿಷಃ. ಸರ್ವೇಭ್ಯಃ ಶ್ರೋತೃಭ್ಯಃ ಮದೀಯಾಃ ಪ್ರಣಾಮಾಃ. ಗತ ಭಾಷಣೆ ವಯಂ ಸರ್ವೇ ಅಶ್ರೌಷ್ಮ ಭಾಸಸ್ಯ ಸಮಸ್ಯಾಯಾಃ ವಿವರಣಂ ತದನಂತರಂ ಪ್ರತಿಜ್ಞಾಯೋಗಂಧರಾಯಣ ನಾಟಕಸ್ಯ ಆದಿಮಾಂಕಸ್ಯ ಕಥಾಸಾರಂ ಚ. ತತ್ರ ಯಸ್ಯಾಶ್ಚೋರಶ್ಚಿಕುರನಿಕರಃ ಕರ್ಣಪೂರೋ ಮಯೂರೋ ಭಾಸೋ ಹಾಸಃ ಕವಿಕುಲಗುರುಃ ಕಾಳಿದಾಸೋ ವಿಲಾಸಃ ಹರ್ಷೋ ಹರ್ಷೋ ಹೃದಯ ವಸತಿ ಪಂಚಬಾಣಸ್ತು ಬಾಣಃ ಕೇಶಾಂ ನೈಷಾ ಕಥಯ ಕವಿತಾ ಕಾಮಿನಿ ಕೌತುಕಾಯ ಇತಿ ಪದ್ಯೆ ಭಾಸಃ ಸರಸ್ವತ್ಯಾಃ ಹಾಸಃ ಇತಿ ಕವಿಃ ವರ್ಣಿತವಾನ್. ತಾದೃಶಸ್ಥಾನಂ ಪ್ರಾಪ್ತವತಃ ಭಾಸಸ್ಯ ತ್ರಯೋದಶಸು ಅಥವಾ ಚತುರ್ದಶಸು ನಾಟಕೇಶು ಏಕಂ ನಾಟಕಂ ಪ್ರತಿಜ್ಞಾಯೌಗಂಧರಾಯಣಂ. ಯದ್ಯಪಿ ತಾಲಪತ್ರೇಷು ಅಸ್ಯ ನಾಟಕಸ್ಯ ಅಂತೆ ಪ್ರತಿಜ್ಞಾ ನಾಟಿಕಾ ಅವಸಿತಾ ಇತಿ ವರ್ತತೆ. ನಾಟಕಸ್ಯ ಹ್ರಸ್ವಂ ರೂಪಂ ನಾಟಿಕಾ ಇತಿ ಕಥ್ಯತೆ. ಬಾಣಸ್ಯ ಹ್ರಸ್ವಂ ರೂಪಂ ಬಾಣಿಕಾ ಇತ್ಯಾದಿ. तथा विद्यमानेपि लोके प्रसिद्धिः प्रतिज्ञायौगन्धरायणम् इत्येव अस्ति. अत्र नायकः यौगन्धरायण एव. उदयनः तत्र प्रस्तूयते किन्तु रङ्गस्य उपरि सः न दृश्यते. तस्य कार्यञ्च अतीव अल्पम् इति कृत्वा यौगन्धरायण एव अत्र नाटक नायकरूपेण दृश्यते. एवञ्च प्रथमाङ्के अस्माभिः श्रुतं प्रद्योतस्य वञ्चनया उदयनः वत्सराजः गृहीतः इति. कपटहस्तिनः उदरात् निर्गताः बहवः योधाः न्यगृह्णन् उदयनम्. तदनन्तरं यद्यपि एषा वार्ता यौगन्धरायणेन श्रुता किन्तु ततः प्रागेव अयं राजा वत्सराजः प्रद्योतस्य नगरं नीतः, उज्जयिनीं नीतः. अत्र कौशाम्ब्यां, कौशाम्बी इति उदयनस्य राजधानी, यौगन्धरायणः प्रतिज्ञां करोति यदि राजानं न आहरामि नास्मि यौगन्धरायणः इति. अत एव अत्र प्रतिज्ञायाः प्राधान्यं, तस्याः प्रतिज्ञायाः निर्वहणं तदेव मुख्यं वस्तु अस्मिन् नाटके. इदानीं द्वितीयं
अंकं प्रविशामः। द्वितीयाङ्कस्य कथावस्तु प्रद्योतस्य राजधान्यां भवति। तत्र मुख्यतया दृश्यमानानि पात्राणि प्रद्योतः, प्रद्योतस्यैव महासेनः इति नाम, तस्य पत्नी अंगारवती, काञ्चुकीयः इति द्वित्राणि पात्राणि तत्र दृश्यन्ते। मुख्यतया प्रद्योतः उदयन निग्रहणस्य कथां शृणोति। तस्मिन्नेव सन्दर्भे प्रद्योतस्य प्रियदुहिता वासवदत्ता, तस्याः विवाहस्य प्रस्तावः तत्र भवति। अतः कन्यायाः पितुः विचाराः कीदृशाः भवन्ति, दुहितुः विवाहस्य विषये कन्यापिता किम् आलोचयति इत्येव मुख्याः विषयाः भवन्ति। तत्र आदौ कश्चन भटः तत्र आगत्य प्रेक्षकान् निवेदयति। वासवदत्तायाः हस्तं गृहीतुं, पाणिपीडनं कर्तुं बहवः राजानः उत्सुकाः। प्रतिदिनमपि दूताः आगच्छन्ति नानाराज्येभ्यः। तथापि महासेनः निराकरणमपि न करोति, अनुग्रहमपि न करोति। तस्य मनसि किं वर्तते? उदयनः वत्सराजः अतीव योग्यः वरः दुहितुः, तेन साकं विवाहः करणीयः। किन्तु अन्ये राजानः दूतान् प्रेषयन्ति, अयं तु दूतं न प्रेषयति। किं कर्तव्यम् इत्येव तस्य मनसि विचारः। एते विषयाः द्वितीय अंके कथं प्रतिपाद्यन्ते इति वयं पश्यामः। महासेनः आगच्छति इति तत्र वार्ता श्रूयते, तस्य वर्णना श्रूयते। ततः महासेनः अतीव गाम्भीर्येण, राजगाम्भीर्येण तत्र आगच्छति। तस्य मनसि किं जायते इति तस्य वचनेन ज्ञायते। किं वदति सः? मम हयखुर भिन्नं मार्गरेणुं नरेन्द्राः मकुटतट विलग्नं भृत्यभूता वहन्ति न च मम परितोषः यन्न मां वत्सराजः प्रणमति गुणशाली कुंजर ज्ञानदृप्तः। यदा महासेनः अश्वेन आगच्छति तदा अश्वस्य खुराः भूमौ पतन्ति खलु, तदा रेणुः उद्गच्छति। तादृश रेणुं मकुटतटविलग्नम्, अन्येषां राज्ञां मकुटं नाम किरीटं, तादृश किरीटस्य उपरि खुर उत्थ धूलिः पतति। तादृश धूलिमपि गौरवेण अन्ये राजानः भृत्यभूताः वहन्ति। तादृशः विनयः अन्येषु सर्वेषु राजसु वर्तते।
किन्तु एतावतापि चक्रवर्तिनः अस्य महासेनस्य हर्षः नास्ति। किमर्थमिति चेत् वत्सराजः तं न प्रणमते। न च मम परितोषः यन्न मां वत्सराजः प्रणमति। दुष्टः अयोग्यः तस्मात् न प्रणमति इति चेत् अन्यः विषयः। सः गुणशाली, ज्ञानवान्, पाण्डित्यवान्, दक्षः, रूपवान्, सर्वं वर्तते, सर्वे गुणाः तस्मिन् सन्ति, तथापि सः मां न प्रणमति। अतः मम परितोषः अद्यापि नास्ति। तादृश अभिनये किं कारणम् इति आलोचयति महासेनः इति चेत् कुञ्जरज्ञानदृप्तः। कुञ्जरः हस्ती, करी, गजः। कुञ्जरः नाम गजः। गजविषये वत्सराजस्य अधिकं ज्ञानं, सर्वमपि स्वभावं, गजानां स्वभावं जानाति। यदा सः वीणां वादयति तदा गजाः स्वयं विनताः भूत्वा तस्य वचनं शृण्वन्ति, वशीभवन्ति। एतादृशं ज्ञानं वत्सराजस्य वर्तते। अत एव दृप्तः, दर्पशाली सः मां न प्रणमति इति कृत्वा अस्य महासेनस्य सर्वदा अतृप्तिः। कदा सः आगत्य मम पादयोः पतति इत्येव तस्य चिन्ता। तदा तत्र कञ्चुकी भवति। काञ्चुकीयः इति ब्रूमः। सर्वेषु नाटकेषु सः कश्चन वृद्धः बहुकालपर्यन्तम् अन्तःपुरे सेवां कृतवान्। राज्ञा राजकुमारीभिः सः पितृवत्, पितामहवत् गौरवेण दृश्यते। अतः तस्य राज्ञा साकम् अपि विस्रम्भेण वक्तुम् अधिकारः अस्ति। तादृशः काञ्चुकीयः। सः वदति, महासेन, प्रतिदिनं दूताः अत्र आगच्छन्ति। अद्य काशीराजेन प्रेषितः जयवन्तिः नाम उपाध्यायः दूतरूपेण आगतः। तस्य बहवः गुणाः सन्ति राज्ञः इति श्रूयते दूतमुखात्। किन्तु भवान् कस्मायपि अङ्गीकारं न ददाति, न च निराकरोति। एवं दोलायमानं भवतः मनः किमर्थं तथा वर्तते? केन कारणेन भवान् कस्मापि अस्त्यात्मकम् उत्तरं न ददाति इति कञ्चुकीयः पृच्छति। तत्र महासेनः वदति, आशा महती वर्तते मम, तादृशः जामाता लभ्येत इति। सर्वगुणवान् जामाता लभ्यताम् इति आशा वर्तते। अतः कारणात् सुलभतया अत्र अङ्गीकारं न ददामि। के ते गुणाः? यान् गुणान् मनसि कृत्य भवान् सर्वान् अपि निराकरोति, न निराकरोति, सर्वेष्वपि मौनं धारयसि। एतद्विषये काशीराजस्य दूताय अतीव उत्तमः सत्कारः कृतः। तत्र कथ्यते, तादृशः सत्कारः विधेयः यं सः उत्तरत्रापि जानाति, उत्तरत्रापि स्मरति इति। अस्माकमपि तादृशः अनुभवः भवति खलु।
एकदा तत्र धारवाडनगरं प्रति गतम्। एकस्मिन् गृहे अतिथिसत्कारः अस्माकं तथा कृतः। तैः तादृशानि भक्ष्याणि पूरी श्रीखण्डादीनि कृतानि इति बहुवर्षानन्तरमपि स्मरामः। यथा अयं जयवन्तिः अत्रत्यम् अतिथिसत्कारं स्मरेत् तादृशः सत्कारः कर्तव्यः इति राज्ञः आदेशः। तत्सर्वमपि कृतम्। किन्तु यस्मिन् विषये दौत्यम् अस्ति तद्विषये अस्तु तर्हि मम दुहितरं भवते दास्यामि इति तद्वाक्यं तु महासेनेन न कथ्यते। तर्हि के गुणाः अपेक्ष्यन्ते तादृशे वरे जामातरी इति काञ्चुकीयः पृच्छति। तदा सः वदति, महासेनः वदति, कुलं तावच्छलाघ्यं प्रथममभिकाङ्क्षैः मनसा उत्तमे कुले जातः स्यात् कुलीनः भवेत्। अयं प्रद्योतः चक्रवर्ती। तादृशस्य जामाता कस्मिन्नपि अनामधेय कुले जातः इति चेत् कथं शोभते। अतः कुलं तावच्छलाघ्यं प्रथमम् अभिकाङ्क्षेहि मनसा। ततः अन्यः गुणः कः अपेक्षते इति, ततः सानुक्रोशम्। अनुक्रोशः नाम करुणा, सहानुभूतिः, अनुक्रोशः इति कथ्यते। ततः सानुक्रोशम् मृदुरपि गुणो ह्येष बलवान् इति वदति। यद्यपि अयं गुणः अतीव मृदुः, करुणारूपः, अनुक्रोशरूपः, तथापि अयं गुणः अतीव बलवान्। एतादृश अनुक्रोशस्य शक्त्यैव राजानः शत्रून् जयन्ति। अपि च मम दुहितुः विषये यदि सः सर्वदा क्रोधनः, कोपनः तथा मा भूत्, तस्य अनुक्रोशः सर्वदा भवेत् इति। तस्मात् मृदुरपि गुणो ह्येष बलवान्। तथैव ततो रूपे कान्तिम् इति वदति। जामातरे तस्य रूपमपि अतीव सुष्ठु भवेत्। रूपे कान्तिमपि अहम् अभिकाङ्क्षे। न खलु गुणतः रूपं मनुष्यस्य न मुख्यं, सः न गुणः। स्त्रीजनभयात् तत्र अन्तःपुरस्य स्त्रियः कुप्येयुः तथा मा भूदिति कृत्वा यद्यपि रूपम् अहं गुणत्वेन न गणयामि, तथापि गृहे स्त्रियः भवन्ति, किं जामाता एतादृशरूपः इति अवहेलनं कुर्वन्ति। तथा मा भूदिति कृत्वा स्त्रीजनभयात् रूपे कान्तिमपि अहम् अभिकाङ्क्षे। ततो वीर्योदग्रं, तस्य राज्ञः अतीव शौर्यमपि भवेत्। न खलु न परिपाल्या युवतयः। युवतयः सर्वदा परिपाल्याः भवन्ति, तेषां पालनं कर्तव्यं। तदर्थं पराक्रमः, शौर्यं, धैर्यम् एतत् सर्वम् अपेक्षितम्। अतः तदपि अपेक्षे। एवं बहूनां गुणानाम् एकस्मिन् दौर्लभ्यात् न कस्मापि अद्यावधि अंगीकारः न दत्तः इति अयं वदति। एतादृशविषये प्रयत्नः कर्तव्यः। कन्यायाः पित्रा एतद् अतीव आलोचनीयं। जामातुः शक्तिः कीदृशी वर्तते इति। किमर्थमिति चेत् वदति, कन्याया वरसम्पत्तिः
पितुः प्रायः प्रयत्नतः एव श्रेष्ठस्य वरस्य लाभः भवति। कन्यायाः वरसम्पत्तिः पितुः प्रायः प्रयत्नतः। भाग्येषु शेषमायत्तम्। यद्यपि अतीव प्रयत्नेन श्रेष्ठः वरः अन्विष्यते, विवाहः क्रियते, तथापि क्वचित् अन्यथा भवति। तत् भाग्यायत्तं। वयं किं कर्तुं शक्नुमः? भाग्येषु शेषमायत्तं दृष्टपूर्वं न चान्यथा। एतावदेव दृष्टम्, अन्यथा अस्मिन् लोके न दृष्टं। तदर्थं कन्यायाः पित्रा महान् प्रयत्नः कर्तव्य एव। तादृशस्य श्रेष्ठस्य वरस्य लाभाय प्रयत्नः कर्तव्य एव। तदेव अहं करोमि। तस्य मनसि तु वर्तते एतादृश सकलगुणसम्पन्नः वत्सराजः उदयनः कौशाम्बीनाथः अस्ति। किन्तु सः यदि कदाचित् दूतं प्रेषयेत्, अस्तु इति वक्तव्यमित्येव महासेनस्य मनसि वर्तते। सः दूतं न प्रेषयति। महासेनस्य चक्रवर्तित्वमपि न अभ्युपगच्छति इत्येव कष्टं वर्तते। अतः महता यत्नेन महत्या वञ्चनयापि सः वत्सराजः ग्राह्यः, गृहीत्वा अत्र आनेयः। तदनन्तरमेव एतादृशः विवाहः सम्पद्यते इति मनसि चिन्ता आसीत् अस्य महासेनस्य। तदा एतादृशः विचारः प्रवृत्तः, विवाहस्य विचारः प्रवृत्तः। कन्यामातरः सर्वदा एतद्विषये चिन्तासक्ताः भवन्ति। इयम् अंगारवती अपि पुनः पुनः मुहुर्मुहुः भर्तारं किं वरः अन्विष्टः, तूष्णीं तिष्ठति महासेनः, किमपि न करोति इत्येव दिने दिने वदति स्म। अतः कारणात् महासेनः वदति, काञ्चुकीयं गत्वा देवी आनीयताम् इति। देवी अपि अत्र आगच्छतु, एतद्विषये भाषितुं शक्यते इति। यदा ज्ञापयति महाराजः इति उक्त्वा काञ्चुकीयः देवीम् अंगारवतीं तत्र आनयति। ततः अंगारवत्याः महासेनस्य च एतद्विषये वाक्यं प्रवर्तते, सम्भाषणं प्रवर्तते। तदा अंगारवती अपि एवमेव वदति, किं कोऽपि निश्चयः कृतः, कस्मै दातव्या वासो दत्ता इति। अद्यापि निश्चयः न कृतः इत्येव प्रद्योतः वदति, महासेनः वदति। तदा अंगारवती केन केन दूताः प्रेषिताः इत्यादि पृष्ट्वा, उदयनः दूतान् न प्रेषयति इति राजा वदति। कस्मात् न प्रेषयति सः? किं मूर्खः सः अथवा दृप्तः? सः अद्यापि बालः, किन्तु अपण्डितः न इति वदति राजा। तदा यदि शीघ्रं विवाहः भवति इति उच्यते तर्हि कन्यायाः मातुः चिन्ता, क्वापि गच्छति दुहिता, दूरे गच्छति, तस्याः का गतिः। यदि
न प्रेष्यते, विवाहः न भवति, तदा सर्वे जनाः पृच्छन्ति भवत्याः पुत्र्याः विवाहः एव न जातः, युवतिः जाता इति। तदा लज्जा आगच्छति, अद्यापि अस्याः पुत्र्याः विवाहो न जातः। एतद्विषये एतत् तस्याः मुखभावं दृष्ट्वा राजा वदति, अदत्तेत्यागता लज्जा, दत्तेति व्यथितं मनः, धर्मस्नेहान्तरे न्यस्ताः दुःखिताः खलु मातरः। तत्र धर्मानुसारेण शीघ्रं दातव्या, पुत्र्याः विवाहः भवतु इत्येव मातुः इच्छा। किन्तु दत्ता प्रतिगृहं यास्यति इति उच्यते चेत् तदा दत्ते इति व्यथितं मनः। इदानीं मम दारिका, मम सुता किमपि न जानाति, तत्र अन्यस्मिन् गृहे कथं जीविष्यति इत्येव तस्याः चिन्ता आरभ्यते। अदत्ते त्यागता लज्जा, दत्ते इति व्यथितं मनः, धर्मस्नेहान्तरे न्यस्ताः। धर्मानुसारेण शीघ्रं विवाहः कर्तव्यः, स्नेहानुसारेण तां त्यक्तुं न शक्यते। धर्मस्नेहान्तरे न्यस्ताः दुःखिताः खलु मातरः इति। तत्र प्रायशः भासस्य काले वा कालिदासस्य काले वा अस्माकं काले वा यदा पुत्र्याः विवाहः जायते तदानीम् एतादृशः क्षणः सर्वेषाम् आगच्छति, कन्यापितॄणां सर्वेषामपि एतादृशं पश्यामः। कन्यादानस्य वेलायां पितुः मातुश्च लोचनयोः अश्रूणि उत्पद्यन्ते इति अद्यापि पश्यामः। अतः सः भावः अत्र व्यक्तीकृतः। एवम् अनयोः भाषमाणयोः तत्र अयं पृच्छति, कः योग्यः वासवदत्तायाः पाणिग्रहणे। अयं तादृशं प्रश्नं पृच्छति, तदा सहसा एकः ब्राह्मणः प्रविश्य वत्सराजः इति उत्तरं ददाति। तस्य सः ब्राह्मणः न जानाति एतादृशः संवादः जायते, एतादृशः प्रश्नः कृतः इति। किन्तु कः अभिप्रेतः अस्य विवाहस्य, कः वरः श्रेष्ठः इति प्रश्ने कृते सहसा तत्र प्रविश्य वत्सराजः इति उक्तम्। किं वत्सराजः इति राजा पृच्छति। कथं सहसा प्रविश्य भवान् वत्सराज इति? वत्सराजो गृहीतः। सः तत्र वत्सराजः एतादृश गजच्छलेन शालङ्कायनेन गृहीतः। शालङ्कायनः मन्त्री कथञ्चित् तं वत्सराजम् उज्जयिनीम् आनीतवान्। अत्र एवञ्च किं वत्सराजः इति, महाराजः मां क्षमताम्, प्रियवचनं वक्तव्यमिति समुदाचारः न लक्षितः। तत्र राज्ञः समीपे कथं वक्तव्यं, कथम् आगत्य किं वक्तव्यमिति समुदाचारः वर्तते, प्रोटोकाल् इति कथयन्ति। किन्तु प्रियवचनं वक्तव्यम् इति कृत्वा सः विस्मृतः, क्षन्तव्यम् इति। प्रियवचनमिति किं प्रियवचनं? वत्सराजो गृहीतः। किमुक्तं भवता? अयं प्रद्योतः महासेनः न विश्वसिति एतत् शक्यमिति। किम् उक्तं भवता? पुनः वद। वत्सराजो गृहीतः। अपि सः उदयनः, कोऽपि वत्सराजः अन्यः तथैव, अथ किम् इति।
किं शतानीकस्य पुत्रः? दृढीकर्तुं शतानीकस्य पुत्रः? आम्, स एव। सहस्रानीकस्य पौत्रः कौशाम्बीशः इति पुनः पुनः पृच्छति। तस्य विश्वासः एव न जायते। वत्सराजं गृहीतुं कथं शक्यते इत्येव तस्य मनसि। स एव तदा पृच्छति अयं राजा, किं योगन्धरायणः उपरतः? योगन्धरायणः किं मृतः? तस्य ग्रहणं। यदि योगन्धरायणः सजीवः तिष्ठति कथं वा वत्सराजं गृहीतुं शक्यते इति। न खलु कौशाम्ब्यां किल, कौशाम्ब्यां वर्तते योगन्धरायणः, तर्हि वत्सराजो न गृहीतः। तदानीमपि अयं न विश्वसिति राजा, तर्हि वत्सराजः न गृहीतः। तदा अयं ब्राह्मणः वदति, वृद्धोऽस्मि ब्राह्मणः, कदाचित् महासेनस्य सन्निधौ मया अनृतं नोक्तम्, अनृतं नोक्तपूर्वम् अस्त्येतत्, एतत्तु सत्यमेव, भवतः असत्यम् अनृतं न कथ्यते इति एतत् वर्तते। किन्तु एतत् कथं शक्यम्? एतावत् भवान् अवादीत्, तथापि मम विश्वासो न जायते। न श्रद्धदामि उदयनग्रहणं त्वयोक्तम्, व्यावर्तनं करतलैरिव मन्दरस्य, यस्याः वेषु रिपवः कथयन्ति शौर्यं, यौगन्धरायण मतानि च न स्वनन्ति। इदानीं यदि कश्चित् आगत्य अतीव विश्वसनीय एव कश्चित् करतलाभ्यां मन्दरपर्वतम् उत्थापितवान् इति वदति चेत् श्रद्धातुं शक्यं वा? कः श्रद्धदाति? एवमेव न श्रद्धदामि वत्सराजग्रहणं, न श्रद्धदामि उदयनग्रहणं त्वयोक्तं, व्यावर्तनं करतलैरिव मन्दरस्य, यस्याह आहवेषु, आहवं नाम युद्धं, युद्धेषु यस्य पराक्रमं सर्वे जनाः वर्णयन्ति, न तावदेव यौगन्धरायण मतानि च न स्वनन्ति। सदा अस्माकं कर्णयोः शब्दायन्ते योगन्धरायणस्य तादृशमन्त्रित्वम्। एवं सति उदयनस्य ग्रहणं जातमिति कथं श्रद्धातुं शक्यते? शालङ्कायनः तदर्थं प्रेषितः, तत्र उदयनं गृहीत्वा अत्र वार्तां प्रेषितवान्। तर्हि कदा सः आगमिष्यति? केन साकं वार्ता प्रेषिता? न केनापि साकं, स्वयं सः आगतः। तत्र खररथ इति शब्दः वर्तते। तादृशकाले, अस्मिन् काले खराः गर्दभाः, तादृशगर्दभानां रथः अपि आसीत्। तादृशरथेन एनम् आनीतवान् इति वदति। स्वयं शालङ्कायनः आगतः इति। अस्य महान् आनन्दः जायते एवं वर्तते चेदिति। तर्हि सत्कारपूर्वकं सः उदयनः पुरं प्रवेशनीयः। यद्यपि सः मम शत्रुः, इदानीं सः युद्धे पराजितः गृहीतः, तथापि तस्य विषये अतीव श्रद्धा रक्षणीया। भवद्भिः एतावद् वदति, कदापि तस्य जातयुद्धविषये यदा गृहीतः
तद्विषये उदयनेन साकं केनापि वाक्यं न वक्तव्यं तद्विषये, अन्यथा तस्य मनसि रोषः स्यात् इति एवं वदति। शत्रुं पश्यन्तु मे पौराः श्रुतपूर्वं स्वकर्मभिः सिंहम् अन्तर्गतामर्षं यज्ञार्थमिव संयुतम्। तत्रापि पश्यन्तु, महासेनः उदयनं सिंहेन साकं तुलयति। यज्ञार्थं कश्चन सिंहः बद्ध्वा आनीयते चेत् तस्मिन् क्षणेपि सिंहस्य शौर्यं तादृशमेव वर्तते। सिंहो न कस्मादपि बिभेति, एवमेव उदयनः तादृशं मम शत्रुं स्वकर्मभिः पूर्वं श्रुतम्। उज्जयिन्याः पौराः कदापि उदयनं न ददृशुः, न दृष्टवन्तः, किन्तु तस्य साहसं, तस्य शौर्यं, तस्य ज्ञानं सर्वमपि श्रुतवन्तः। ते इदानीं पश्यन्तु, सर्वे जनाः पश्यन्तु, न कश्चित् उत्सारणीयः। यदा राजानः आगच्छन्ति तदा उत्सरत आर्याः इति जनाः दूरे प्रेष्यन्ते, तथा न कर्तव्यं। सर्वेपि उदयनं पश्यन्तु इति वदति। शत्रुं पश्यन्तु मे पौराः श्रुतपूर्वं स्वकर्मभिः सिंहम् अन्तर्गतामर्षम्, अमर्षः क्रोधः, अन्तर्गतामर्षं यज्ञार्थम् इव संयतम् इति तद्विषये वदति। तदा अंगारवती पतिं पृच्छति, अयम् एवम् आनीतः, अस्यैव कृते अस्माभिः वासवदत्ता कस्मापि न दीयते। मनसि वर्तते तस्याः अपि, अयमेव योग्यः वरः इति कृत्वा सा तथा वदति। किमर्थं सः भवन्तम् एतद्विषये न याचते इति वदति। दूतप्रेषणं याचनम् अस्तु नाम दूरे, महासेन शब्दमपि न सहते उदयनः। महासेन शब्दमपि न सहते। तदा स्वकथां कथयति। मम पराक्रमः कीदृशो वर्तते प्रपञ्चे इति चेत्, सर्वत्रापि प्रपञ्चे मम शासनं दीप्तः अग्निरिव प्रसरति, किन्तु उदयनस्य राज्ये न प्रसरति। अग्निः कक्षैवोत्सृष्टो दहत् कामेन मेदिनीम्। अस्य उदयनस्य अस्य मे शासनं दीप्तं विषयांते अवसीदति। विषयः नाम राज्यं, देशः। अस्य देशस्य सीमायां मम सर्वं शासनं विरमति, तत्र न गच्छति इति उदयनस्य पराक्रमं एषोपि वर्णयति। तदा तत्र शालङ्कायनः एकेन भटेन साकं घोषवतीं नाम उदयनस्य वीणां प्रेषयति। उदयनः गृहीतः, उदयनस्य घोषवती नाम वीणा वर्तते, सापि गृहीता। अनुचराः सेवकाः किं कुर्वन्ति इति चेत्, यदा क्वापि गत्वा किञ्चित् अमूल्यं वस्तु, अपूर्वं वस्तु गृह्यते चेत् प्रथमं राज्ञे तद् दर्शयितुम् इच्छन्ति। अतः शालङ्कायनेन घोषवती महासेनाय प्रेषिता। इयं घोषवती नाम वीणा आत्मसात् करोतु महासेनः
इति सः भटः वदति। तां घोषवतीं दृष्ट्वा अनेन महासेनेनापि उदयनस्य वीणायाः महत्त्वं सम्यक् ज्ञातमेव। अतः वदति श्रुतिसुखमधुरा स्वभावरक्ता कर्णमुखोल्लिखित अग्रघृष्टतन्त्री ऋषिवचनगतेव मन्त्रविद्या गजहृदयानि बलात् वशीकरोति। अस्याः घोषवत्याः वीणायाः प्रभावं महिमानं महासेनोऽपि जानाति। अतः वदति श्रुतिसुखमधुरा, इयं न साधारणी अपि तु श्रुतिसुखमधुरा, स्वभावरक्ता, स्वभावेनैव सर्वेषु अनुरागम् उत्पादयति, स्वभावरक्ता, करज मुखोल्लिखित अग्रघृष्टतन्त्री, करजः इति नखः, करे जायते इति करजः, करज मुखात् उल्लिखित अग्रघृष्टतन्त्री, वीणायाः तन्त्रीं करजेन तत्र वादयन्ति, अतः करज मुखोल्लिखित अग्रघृष्टतन्त्री ऋषिवचनगते एव मन्त्रविद्या। यथा ऋषीणां वचने मन्त्रविद्या सर्वानपि वशीकरोति, एवमेव इयं घोषवती स्वनादेन गजान् वशीकरोति। गजहृदयानि बलाद् वशीकरोति इति घोषवत्याः वैशिष्ट्यं महासेनः स्वयम् उल्लिखति। एतादृशी घोषवती। तदा अंगारवती स्वदुहितुः वासवदत्तायाः विषये, वासवदत्ता क्व, वासवदत्ता किं करोति इति, तदा अंगारवती वदति सा अन्यां काञ्चित् वीणायां वैतालिक्या शिक्षमाणाम् अपश्यत्, स्वयमपि वीणां वादयितुं शक्तिं प्राप्तुं सा इच्छति, अतः तत्र गता इति अंगारवती वदति। एतत् महासेनस्य मनसि वर्तते। इदानीं घोषवती लब्धा। प्रियवस्तु, अमूल्यं वस्तु, अनर्घ्यं वस्तु यदा लब्धं तदा अत्यंत प्रियेभ्यः तत् दातव्यम्। कस्मै इयं घोषवती दातव्या इति आलोचयति। अस्य महासेनस्य द्वौ पुत्रौ, गोपालकः अनुपालकः इति द्वौ पुत्रौ, वासवदत्ता इति पुत्री। तत्र तयोः विषये किं ज्येष्ठाय पुत्राय दातव्या घोषवती अथवा द्वितीयाय पुत्राय इत्यादि तस्य मनसि आलोचना भवति। अतः एवं चिन्तयति। अर्थशास्त्र गुणग्राही ज्येष्ठो गोपालकस्तुतः। अयं ज्येष्ठः गोपालकः वर्तते खलु, पुत्रः, सः सर्वदा अर्थशास्त्रस्य अध्ययने निरतः। राज्यं कथं शासनीयं, शत्रुभिः साकं सन्धिः कदा कर्तव्यः, कदा आसनं कर्तव्यं, कदा धावनं कर्तव्यम् इत्यादि सामदान भेद दंड उपायानां विषये तस्य आसक्तिः। तत्रैव तस्य
संगीते वा काव्ये वा गाने वा आसक्तिः नास्ति। अर्थशास्त्रगुणग्राही ज्येष्ठो गोपालकसुतः। साहित्य संगीतद्वेषी कलाद्वेषी व्यायामासक्तः द्वितीयः सुतः अनुपालकः। ताभ्यां वीणायाः प्रदानेन किं प्रयोजनम्? अतः इयं वासवदत्ता अंगारवत्या उक्ता, सा वीणां शिक्षिष्ये इति कृत्वा वैतालिक्याः समीपं गतवती इति। अतः तस्यै दीयते चेत् अनुकूलं भवेत्, वासवदत्तायै दास्यामि इति महासेनः। पूर्वमेव सा वीणावादने आसक्ता, इदानीं नूतना एतादृशी वीणापि लभ्यते चेत् उन्मत्ता भविष्यति इति अंगारवती। भवतु भवतु, क्रीडतु क्रीडतु। श्वशुरगृहे एतत् सर्वं न सम्भाव्यते। अत्र मातृगृहे यदा वर्तते तदा एतादृशी क्रीडा भवतु वीणया साकम् अन्येन साकं। तत्र पत्युः गृहे श्वश्रूः भविष्यति, तदा एतत् सर्वं कर्तुं न शक्यते। इदानीं क्रीडतु तावत् इति पितृसहजवात्सल्येन महासेनः वदति। ततः अयं चिन्तयति, महासेनः चिन्तयति अस्य वत्सराजस्य विषये। पूर्वं तावद्वैरम् अस्यावलेपात् आनीतेऽस्मिन् स्यात्तु मध्यस्थता मे युद्धक्लिष्टं संशयस्थं विपन्नं श्रुत्वा त्वेनं संशयं चिन्तयामि। पूर्वं तावत् अस्य अवलेपात्, अवलेपो नाम गर्वः, अस्य उदयनस्य गर्वः वर्तते इति कृत्वा मम वैरम् आसीत्। मम चक्रवर्तित्वम् अयं नाङ्गीकरोति, मां न नमस्करोति इति कृत्वा तस्मिन् मम वैरमासीत्। आनीतेऽस्मिन्, सः निगृहीतः, अस्माकं नगरम् आनीतः इति यदा श्रूयते तदा तावत् मध्यस्थता मे, न वैरं न स्नेहः, तादृशी मध्यस्थता। किन्तु सः एतादृशग्रहणवेलायाम् अतीव सैनिकैः प्रहृतः, ताडितः, कर्कशाभिः लताभिः बद्धः इत्यादिकं श्रुत्वा युद्धक्लिष्टं क्लेशे पतितं तं ज्ञात्वा इदानीं तस्मिन् स्नेह एव कर्तव्यो वा इति मम मनः संशयापन्नम् इति क्रमशः भावस्य परिवर्तन कथं जायते इत्यादिकमपि तत्र दर्शयति। एतावत्पर्यन्तं द्वितीयस्य अंकस्य विचारः। तृतीयाङ्कस्य प्रारम्भात् पूर्वम् एतदस्माभिः ज्ञातव्यम्। तत्र विष्कम्भके कश्चित् वदति, कदाचित् वासवदत्ता नगरस्य अन्यं भागं गन्तुमीहमाना प्रवृत्ता। शिबिकायां पश्यामः खलु, द्वौ पुरुषौ शिबिकां वहतः, तत्र राजकुमारी तत्र उपविष्टा भवति इति, तथा सा गच्छति स्म। किन्तु राजमार्गे
अतिवृष्ट्या तत्र पङ्कः वर्तते इति कृत्वा तं मार्गं विहाय अन्येन मार्गेण सा आनीयते स्म। तस्मिन् मार्गे कारागृहं यत्र वत्सराजः निबद्धः, सः वातायनेन सर्वमपि पश्यति स्म। तदा सा आगता। सा तावत् अवगुण्ठनादिकं न धृतवती। शास्त्रे किं वर्तते इति चेत् कन्यादर्शनं न दोषाय इति। ऊढानां विवाहानन्तरं तासां मुखस्य दर्शनं न कर्तव्यम् इति अवगुण्ठनं धारयन्ति। किन्तु कन्यादर्शने तादृशः प्रतिबन्धकः नास्ति इति कृत्वा तादृशं किमपि नासीत्। तत्र स्कन्धपरिवर्तनं कर्तव्यं पुरुषयोः इत्यादि दृष्ट्या किञ्चित् कालं तत्र स्थिता। तस्याः दर्शनेन उदयनस्य मनसि परिवर्तनं जातं। यद्यपि तावत्पर्यन्तं सः तत्र कारागृहे बन्दी, किन्तु इदानीं तस्य तत्सर्वं विस्मृतं। तस्यां तस्य अनुरागः सञ्जातः इति एकः विषयः। ततश्च अत्र कौशाम्ब्यां यौगन्धरायणः येन केनापि मार्गेण वत्सराजः स्वनगरम् आनेतव्यः। तत्र यादृशेन छलेन वत्सराजो निगृहीतः तादृशेनैव उपायेन वत्सराजः आनेतव्यः। वत्सराजस्य ग्रहणाय गजच्छलं प्रयुक्तं। कृत्रिमः गजः तत्र आनीतः। अतः गजस्य उपायेनैव अयम् आनेतव्यः इति यौगन्धरायणेन निश्चितं। सः उन्मत्तकस्य वेषं धृत्वा अत्र आगतः। तेन साकं रुमण्वान् इति अन्यः मन्त्री अपि वेषान्तरेण आगतः भिक्षुकादिरूपेण। यथा केनापि न ज्ञायेत अत्र कौशाम्बीतः केचन आगताः इति। न तावदेव बहवः सैनिकाः अपि अत्र प्रविष्टाः। ते सर्वे सिद्धाः सन्ति यदा कदापि वत्सराजम् अपहृत्य स्वदेशं नेतुम् इति अस्माभिः ज्ञातव्यम्। एतादृशसन्दर्भे तत्र यौगन्धरायणः उन्मत्तकवेषधारी एवं विदूषकः वेषधारी, ते सर्वेपि प्राकृतभाषायां भाषन्ते। यौगन्धरायणः स्वरूपे मन्त्रिरूपे तु संस्कृतभाषायां भाषते, किन्तु उन्मत्तकवेषधारी प्राकृतभाषायां भाषते। तेषां भाषणेषु कीदृशी सिद्धता वत्सराजस्य स्वदेशनयनाय क्रियते इत्यपि तैः व्यर्थैः पदैः तथा उच्यते। यद्यपि ते मोदकाः प्रवर्तन्ते, मोदकाः क्वनीयन्ते इत्यादि अनर्थकं भाषणमेव कुर्वन्ति जनाः। ते उन्मत्ताः, एतेषां वाचि किमपि ग्राह्यं नास्ति इत्येव चिन्तयेयुः, तथा भाषन्ते। किन्तु मोदकाः इत्यस्य अयं वत्सराजः इत्यर्थः भवति। ते अत्र निक्षिप्ताः, क्व गताः इत्यादिकं, मोदकाः क्व गताः, अहं मोदकं खादितवान्, अहं दृष्टवान् इत्यादिकं ते वदन्ति। किन्तु तादृशसन्दर्भं परित्यज्य तत्र ते परस्परं वदन्ति, एतादृशं सम्भाषणं प्रवर्तते। तदनन्तरं तु ते अग्निगृहं प्रविशन्ति।
अग्निगृहे साधारणाः जनाः नागच्छन्ति। तत्र पुनः कस्मादपि कष्टं न भवति, न कोऽपि अस्माकं वाक्यं शृणोति इति दृढीकृत्य तत्र उच्यते प्राकारस्य उन्नतत्वात् श्वानः नागच्छन्ति इति। मोदकानां ग्रहणाय श्वानः नागच्छन्ति इति प्राकृतभाषायां ते वदन्ति। तस्य अभिप्रायः कः इति चेत् अत्र तादृशरक्षा वर्तते, अतः अत्रत्याः राजभटाः अत्र नागच्छन्ति, अस्माकं वाचं न शृण्वन्ति इति मुख्यः अर्थः भवति। तथा तत्र आगत्य तदनन्तरं परस्परं संस्कृतभाषायां भाषन्ते, अन्यः कोऽपि न शृणोति इति दृढीकृत्य। अहः समुत्तीर्य निशा प्रतीक्षते, शुभे प्रभाते दिवसोऽनुचिन्त्यते, अनागतार्थान्यशुभानि पश्यतां, गतं गतं कालमवेक्ष्य निर्वृतिः। दिवसः भवति, दिवसानन्तरं निशा भवति। दिवसे सर्वत्र प्रकाशः, निशायां सर्वत्र अन्धकारः इति भवत्येव। एवञ्च अहः समुत्तीर्य निशा प्रतीक्षते, तदनन्तरं शुभे प्रभाते, पुनः यदा प्रभातं जायते तदा दिवसः अनुचिन्त्यते। एवं कदाचित् प्रकाशं वदामः, कदाचित् अप्रकाशं वदामः। अनन्तरार्थान्यशुभानि पश्यताम्। केचन जनाः भवन्ति, तेषां स्वभावः कः इति चेत् सर्वदा अशुभमेव चिन्तयन्ति। यदि अद्य वृष्टिः वर्तते तदा वज्रेण अहम् आहतः भविष्यामि इति चेत् मम प्राणाः निर्यान्ति, किं कर्तव्यम्? यदि चोराः आगत्य सर्वमपि लुण्ठेयुः तदानीं किं कर्तव्यम् इत्यादिकमेव ते आलोचयन्ति। तेषां विषये वदति अनागतार्थानि अशुभानि पश्यताम्। यानि अनागतानि, भविष्ये यानि भविष्यन्ति तानि अशुभान्येव इति ये पश्यन्ति, तेषां गतं गतं कालम् अपेक्ष्य निर्वृतिः। ये अयं कालः गतः, कोऽपि अनर्थः न जातः इत्येव तेषां सन्तोषः। ततः वदति व्यवहारेष्वसाध्यानां लोके वा प्रतिरज्यतां, प्रभाते दृष्टदोषाणां वैरिणां रजनीभयम्। प्रभाते दृष्टदोषाणां, प्रभातं भवति इत्येव तत्र दोषं ये पश्यन्ति तेषां रजन्याम् अधिकं भयं भवति इत्यत्र को विशेषः अवश्यं भविष्यति। तदा योगन्धरायणः पृच्छति विदूषकं, भवता उदयनस्य विषये किं किं कृतं, किं किं जातम् इत्यादि। तदा वदति एवं सः तत्र दृश्यते, स्नातस्य यस्य यदा सः स्नानं करोति, यदा सः दैवं स्मरति, तदा तु केवलम् अशुभाः शब्दाः कारागृहस्थानां श्रूयन्ते। तादृशस्थितौ वर्तते, तादृशकष्टे वर्तते। तदा योगन्धरायणः वदति स्नातस्य यस्य समुपस्थितदैवतस्य पुण्याः घोषविरमे पटः नदन्ति, तस्यैव कालविभवात् तिथिपूजनेषु दैवप्रमाणचलिताः निगलास्वनन्ति। यदा
अस्माकं राजा राजधान्यां कौशाम्ब्याम् आसीत्। तदा सः स्नानं कृत्वा दैवतं समुपतिष्ठते स्म। दैवतं पूजयितुं तत्र गच्छति स्म। तदा पुण्याः घोषाः भवन्ति स्म, वैदिकानां मन्त्रघोषाः भवन्ति स्म। पटहाः नदन्ति स्म। पटहः इति वाद्यविशेषः। ते वाद्यविशेषाः दुन्दुभयः स्वनन्ति स्म। किन्तु तस्यैव कालविभवात् कालस्य महिमा वर्तते खलु। अतः इदानीम् अयं कारागृहे शृङ्खलाभिः बद्धः। अतः दैवतनमस्कारं कर्तुं यदा सः प्रयतते तदा शृङ्खलानां शब्दः श्रूयते। यदा हस्तः उद्यम्यते तदा तत्र स्थितः शृङ्खला शब्दं करोति खलु। तस्यैव कालविभवात् तिथिपूजनेषु दैवप्रणामचलिताः निगलाः स्वनन्ति। निगलाः शृङ्खलाः। तर्हि किं कर्तव्यम्? तदा विदूषकः अस्माकं राजा योगन्धरायणस्तु वदति एतादृशी व्यवस्था कृता। का व्यवस्था इति चेत् प्रद्योतस्य कश्चन महान् गजः नलागिरिः इति। नलागिरिः नाम हस्ती आसीत्। तत्र तादृश गजस्य मद्यपानं कारयितुं व्यवस्था कृता आसीत्। एवं धूमः तत्र प्रसारणीयः, येन गजः उद्रिक्तः भविष्यति। यदा नलागिरिः उद्रिक्तो भूत्वा उज्जयिन्याः वीथीषु सञ्चरति, जनाः सर्वे बिभ्यति। तस्य नियन्त्रणं कर्तुं न शक्यते। तदा प्रद्योतः मार्गान्तरं विना उदयनं शृङ्खला विमुक्तं कृत्वा तस्मै घोषवतीं दत्वा नलागिरेः वशीकरणं त्वया कर्तव्यमिति तं विमुञ्चति। तमेव आश्रित्य तदानीमेव सः मोचयितव्यः इति तस्य स्थितिः आसीत्। किन्तु विदूषकः वदति तव उपायः विपत्स्यते, विपत्तिं प्राप्नोति। किमर्थमिति चेत् इदानीम् अस्माकं राजा एवं स्वनगरं गन्तुं न सिद्धः। सः वासवदत्तायाः अनुरागेण बद्धः वर्तते। सः उक्तवान्, उदयनः उक्तवान्, वासवदत्तया विना अहं कौशाम्बीं न गच्छामि इति। अस्माकम् उपायाः विफलीभविष्यन्ति, किं कर्तव्यम् इति विदूषकः वदति। योगन्धरायणः पुनरपि आलोच्य यदि तञ्चैव ताञ्चैव आयतलोचनां नाहरामि नृपञ्चैव नास्मि योगन्धरायणः इति द्वितीयां प्रतिज्ञां करोति। यदि ताञ्चैव आयतलोचनां तां घोषवतीं तं गजं ताम् आयतलोचनां वासवदत्तां नृपञ्चैव यदि न आहरामि
नास्म्येव गन्धरायणः। अतः तेषाम् उपाये परिवर्तना जायते। तथा परिवर्तनं कृत्वा ते आलोचनां कुर्वन्ति। तादृश आलोचनानुसारेण एवं नलागिरिः हस्ती उद्रिक्तः कर्तव्यः। एतावता कालेन किं जातमिति एतदपि यद्यपि नाटके प्रत्यक्षतया न कथ्यते, किन्तु ज्ञायते इयं वासवदत्ता वीणाज्ञानाय तत्र यत्र वत्सराजः बद्धः आसीत् तत्रैव गत्वा तस्य शिष्या भवति। तस्य शिष्या भूत्वा वीणावादनस्य तन्त्राणि जानाति। अतः तयोः मध्ये अतीव दृढः अनुरागः उत्पन्नः वर्तते। अस्य यौगन्धरायणस्य मार्गदर्शनेन ता उभावपि वासवदत्तोदयनौ द्वावपि इतः पलायनं कर्तुं सिद्धौ भवतः। तत्र वासवदत्तायाः एका करेणुः वर्तते। करेणुः स्त्री गजः, गजस्य स्त्री गजी इति वक्तुं शक्यते। तया भद्रवत्या ताभ्यां द्वाभ्यामपि पलायनं कर्तव्यं। यौगन्धरायणस्य सैनिकाः ये प्रद्योतस्य जनाः भटाः तौ गृहीतुं प्रयतेते तयोः निरोधं कुर्युः इति एतादृशी व्यवस्था क्रियते। तादृशव्यवस्थानुसारेण प्रयत्नं कुर्वन्ति। अतः तत्र यौगन्धरायणस्य आप्तः सेवकः नलागिरेः गजस्य उद्रिक्तत्वं प्रापयितुं मदोन्मत्तत्वं प्रापयितुं सर्वं प्रयत्नं करोति। सः अभिनयति स्वयम् अहं मद्यं पीतवान् इति, तथैव सः चलति। तस्य वचनं वर्तते, धन्याः सुराभिर्मत्ताः, धन्याः सुराभिरनुलिप्ताः, धन्याः सुराभिस्नाताः, धन्याः सुराभिः संज्ञापिताः। स्नानमपि सुरया कर्तव्यं, पानमपि सुरायामेव सुराया कर्तव्यं, शरीरस्य लेपनमपि सुरया कर्तव्यम्। अयमेव स्वर्गः इति सः क्रीडां करोति। एवम् एतादृशं वाचं वदति। तदनन्तरं नवं शरावं सलिलैः सुपूर्णं सुसंस्कृतं दर्भकृतोत्तरीयं तत्तस्य माभूत् नरकं स गच्छेत् यो भर्तृपिण्डस्य कृतेन युज्येत्। तत्र राज्ञः कृते प्राणान् त्यक्त्वा अत्र युद्धं कर्तव्यम्। प्रद्योतस्य अक्षौहिणी सेना वर्तते। तस्याः सेनायाः कतिपयैरस्माभिः स्तम्भनं कर्तव्यं। यथा वासवदत्ता वत्सराजौ सक्षेमं कौशाम्बीं प्राप्नुयातां, तथा अस्तावत्पर्यन्तम् अस्माभिः अत्र युद्धे स्थित्वा अक्षौहिण्याः स्तम्भनं कर्तव्यम्। तत्र योधस्य कर्तव्यम् एवम् उच्यते, नवं शरावं सलिलैः सुपूर्णं सुसंस्कृतं दर्भकृतोत्तरीयं तत्तस्य माभूत्। यः
भर्तुः यः राज्ञः प्राणरक्षणाय न युध्येत् तस्य एतादृशं न स्यात्, तस्य मृतस्यापि एतादृशं न लभ्यते। तत्तस्य मा भूत् नरकं स गच्छेत् यो भर्तृपिण्डस्य कृते न युध्येत्। अतः अस्माभिः तथा युद्धं कर्तव्यमिति उपदिशति योगन्धरायणः। तदर्थं सर्वे सिद्धाः भवन्ति। अतः तथैव भवति। उदयनः वासवदत्तया साकं भद्रवतीम् आरुह्य निर्गच्छति। सा वार्ता ज्ञायते। महासेनेनापि ज्ञायते। अंगारवत्या वासवदत्तायाः मात्रापि ज्ञायते। अहो किं कृतम्, अस्माभिः वीणाशिक्षणव्याजेन भवते समर्पिता वासवदत्ता, योग्यरूपेण विवाहः कर्तव्यः इति आवयोः मनसि आसीत्। ततः प्रागेव अयम् अपजहार, अपहृतवान् इति तस्याः अतीव दुःखं भवति। एतत् सर्वमपि तत्र सूचितं नाटके। तौ पलायितौ। तादृशसमये अयं यौगन्धरायणः अतीव शौर्येण अतीव धैर्येण युद्धं करोति। तस्य युद्धस्य वर्णनं वर्तते। ततः मध्ये संशयाः भवन्ति, किं सः गन्तुं शक्नोति वत्सराजः स्वदेशं प्रति? एते सैनिकाः तत्र गत्वा तं मार्गमध्ये एव निगृह्णन्ति इत्यादि। तत् सर्वथापि न शक्यते इति योगन्धरायणस्य विश्वासः वर्तते। तथैव तौ द्वावपि कौशाम्बीं प्राप्नुतः। किन्तु तावता कालेन अत्र युद्धं प्रवर्तते। प्रद्योतस्य अक्षौहिणी सेना। एते तु योगन्धरायणस्य सहायाः अङ्गुलीगण्याः केचन एव। समस्तेन पराक्रमेण एते स्तम्भयन्ति। तथापि योगन्धरायणस्य खड्गः एकस्य गजस्य दन्तेन घट्टितः छिन्नः पतति, निरायुधः भवति सः। तदा योधाः तं परिवृत्य गृह्णन्ति। योगन्धरायणोऽपि बद्धः भवति। योगन्धरायणे बद्धे तम् अतीव गौरवेण पश्यन्ति सर्वे। तादृशः आदेशः भवति। शालङ्कायनः एतद्विषयं तत्र उक्तवान्। प्रद्योतस्य महामन्त्री यथा उदयनस्य महामन्त्री योगन्धरायणः, तथा प्रद्योतस्य महामन्त्री भरतरोहकः इति। भरतरोहकः इति। तेनैव अरण्ये कृत्रिमगज उपायः कृतः। तस्यैव आलोचना। इदानीं तादृशं गजमेव आश्रित्य उपयुज्य उदयनं बन्धनमुक्तं कृत्वा न केवलम् उदयनं योगन्धरायणः तत्र नीतवान्, अपि तु वासवदत्तामपि नीतवान् इति ज्ञात्वा तस्य भरतरोहकस्य मनसि अतीव कोपः वर्तते। सः योगन्धरायणं दूषितुम् आगच्छति। तथापि योगन्धरायणस्य दर्शनेन तस्य मनसि परिवर्तना जायते। निशितविमलखड्गः संहृतोन्मत्तवेषः कनकरचितचर्मव्यग्र
अमग्रहस्तः विरचित बहुचीरः पाण्डुराबद्धपट्टः तडिदिव पयोदः किञ्चिदुद्गीर्णचन्द्रः हत्वा गजान् स गजिनः सहयांश्च योधान् अक्षौहिणीम् अपि विगाह्य बलान्मुहूर्तं नागेन्द्र दंत मुसल हत भग्न बाहुः भ्रष्टायुधोपि न निवृत्त पदो अभियातः। नागेन्द्र नागशब्द से गजः इत्यर्थः तादृश गजेन्द्रस्य दंतेन भ्रष्टायुधः अभवत् तथापि न निवृत्तपदः स्वपृष्ठं न दर्शितवान् सः युध्यमाने एव स्थितः तथा गृहीतः हा धिक् ग्रहणमुपगतः खलु आर्य योगन्धरायणः इति। ततः सः योगन्धरायणः नीयते तत्र कविः वदति योगन्धरायणः बद्धबाहुः बाहुद्वयमपि रज्ज्वा बद्धं वर्तते बद्धबाहुः फलकशयनेन आनीयमानः अतीव श्रान्तः रक्तं स्रवति अतः स्ट्रेचर् इति कथ्यते खलु फलकशयनम् इति फलकशयनेन आनीयमानः तत्र दृश्यते। तदापि योगन्धरायणस्य मनः कीदृशं वर्तते इति चेत् मम कर्तव्यं मया कृतं मम कर्तव्यं राज्ञः बन्धनात् मोचनं स्वदेशप्रापणं तत्र अहम् इदानीं सफलः एव यदि बद्धः सः अन्यः विषयः रिपुगतम् अपनीय वत्सराजं ग्रहणमुपेत्य रणे स्वशस्त्रदोषात् अयम् अहम् अपनीत भर्तृदुःखो जितमिति राजकुल सुखं विशामि जितं मया जयः प्राप्तः इत्येव अत्र राजकुलं विशामि प्रद्योतस्य गृहम् अहं प्रविशामि इति वदति। तस्य यः पराजयः जातः सः आयुधदोषात् न पुरुषदोषात् इति तत्र वचनम् आगच्छति। मया हि वैरं भयं परिभवञ्च समं विहाय कृत्वा नयैश्च विनयैश्च शरैश्च कर्म शत्रो श्रियञ्च सुहृदाम् ऐशश्च हित्वा प्राप्तो जयश्च नृपतिश्च महाश्च शब्दः जयः प्राप्तः नृपतिः मया प्राप्तः योगन्धरायणो महान् इति शब्दश्च प्राप्तः इतः परं किम् अपेक्षते। पश्यन्तु मां नरपतेः पुरुषाः सतत्वाः ससत्वाः राजानुरागनियमेन विपद्यमानम् अहं किमर्थं विपन्नः इति चेत् राजानुरागनियमेन विपद्यमानम् ये प्रार्थयन्ति च मनोभिरमात्यशब्दं तेषां स्थिरी भवतु नश्यतु वाभिलाषः। बहवः अपेक्षन्ते अहमपि मन्त्री भवेयम् अहं राज्ञः अमात्यः भवेयम्। अमात्य शब्दस्य अर्थः ज्ञातो वा? अमात्यः इति किमर्थं मन्त्रिणं वदन्ति? अमा इति अव्ययस्य सः इत्यर्थः। अमा भवति राज्ञा सह सर्वदा भवति इति कृत्वा अमात्यः। अमावस्या सूर्याचन्द्रमसौ तस्मिन् दिने सह भवतः एकस्यां रेखायां भवतः अतः कृत्वा अमा वसन्ति यस्यां सा अमावस्या। एवं अमात्यः इहत्यः अव्ययेभ्यः त्यक् इति प्रत्ययः भवति। अत्रत्यः अत्र यः भवति सः अत्रत्यः तत्रत्यः इहत्यः इति। एवमेव अमात्यः अमा इति अव्ययम् अमात्यः इति। अमात्यपदं बहवः वाञ्छन्ति। ये तथा आशां कुर्वन्ति
ते मां पश्यन्तु, मां दृष्ट्वा तेषाम् आशा स्थिरीभवतु अथवा नश्यतु। ये तावत् भयशीलाः, अहो अमात्यपदव्याम् एतादृशी विपत्तिः अस्ति, बन्धनं भविष्यति, मरणदण्डना भविष्यति, वधदण्डः भविष्यति इति कृत्वा ये बिभ्यति तेषाम् अमात्यत्वाशा शिथिलीभवतु। अथवा ये धैर्यशालिनः, एतादृशमपि कष्टं सोढुम् अहं सिद्धः, मम मरणं वा भवतु, कारागृहवासो वा भवतु, यत्किमपि भवतु, अहम् अमात्यो भवितुम् इच्छामि इति येषां धैर्यं वर्तते तेषाम् आशा स्थिरीभवतु। पश्यन्तु मां नरपतेः पुरुषाः ससत्त्वाः, ससत्त्वाः इति अत एव वदति, येषां सत्त्वं वर्तते ते राजानुरागनियमेन विपद्यमानम्। इदानीम् अहं विपद्ये, विपत्तौ वर्ते। ये प्रार्थयन्ति च मनोभिः अमात्यशब्दं तेषां स्थिरीभवतु, नश्यतु वा अभिलाषः। तदा तत्र भरतरोहकः आगच्छति, तयोः मिलनं भवति, द्वयोः महामन्त्रिणोः। भरतरोहकः वदति, आहा एतादृशी स्थितिः तव। वञ्चनया स्वकार्यं साधितवान् खलु भवान्, वञ्चनाभिः। इदानीं भवद्भिः मन्त्रिभिः बहु बहु भण्यते। अग्निं बद्ध्वा वत्सराजाभिधानं, यस्मिन् काले सर्वतो रक्षणीयं तस्मिन् काले सुप्तमासीदमात्यैः। नीते रत्ने भाजने को निरोधः। यदा वत्सराजरूपः अग्निः अत्र बद्धः आसीत् तदानीं भवद्भिः जागरूकैः भवितव्यमासीत्। तदानीं सम्यक् सुप्तं, केवलं स्वापः कृतः, निद्रा कृता। इदानीं तस्मिन् गते सति, स्वदेशं गते सति इदानीं भवद्भिः बहु भाष्यते। एतत् कथं वर्तते इति चेत्, रत्ने कस्मिंश्चित् भाजने कस्याञ्चित् पेटिकायां रत्नं वर्तते, तादृशं रत्नं चोरैः अपहृतं। तदनन्तरं भाजनं दृढं गृहीतुं प्रयत्नं कुर्वन्ति। किं प्रयोजनम्? उदयनः गतः, यौगन्धरायणः बद्धः, किं प्रयोजनं यौगन्धरायणस्य बन्धनेन? अहो छलेन आगत गजारंभस्य आत्मसंभावना, केवलं छलेन भवान् स्वराजम् उदयनं नीतवान्। एतावतापि एवं अतीव संरम्भं करोषि इति भर्तरोहकः वदति। यैः छलेन अस्माकं राजा गृहीतः तेषां छलेनैव उत्तरं देयम्, अतः मया एवं कृतम् इति यौगन्धरायणः उत्तरं वदति। या सा मल्लिकसालवृक्षरचिता नागाश्रिता वञ्चना, बद्धसेवितवह्नि नो नरपतिः बाहूपधानां क्षितिं, राज्ञो वारणनिग्रहे परिचयात् वीणाश्रिता वञ्चना, पूर्वं प्रस्तुतमेव यामि भवता नैवापराधो मम इति योगन्धरायणस्य उत्तरम्। या सा
मल्लिकसालवृक्षरचिता सः कृत्रिमः गजः सालवृक्षाणां मध्ये मल्लिकालतानां मध्ये स्थापितः मल्लिकसालवृक्ष रचिता नागाश्रिता वञ्चना गजाश्रिता वञ्चना त्वया कृता बद्धः सेवितवान्हिनो नरपतिः बद्धः अपि भवन्तः असेवन्त उदयनं बाहूपधानां क्षितिम् उपधानं पिल्लो इत्यस्य अर्थः उपधानं तु उपबर्हः इत्यवरः उपबर्हः उपधानम् इति तत्र शिरसः अधस्तात् यत्किमपि स्थाप्यते शयनवेलायां तस्य उपधानम् इति अन्यत् उपधानं नासीत् कारागृहे वत्सराजस्य बाहुमेव उपधानं कृत्वा सः शयितवान् बाहूपधानां क्षितिं भवन्तः अकल्पयन् अस्माकं राज्ञः वारणनिग्रहे परिचयात् वारणशब्दस्यापि गजः इत्यर्थः वारणः गजः वारणनिग्रहे परिचयात् तस्य नैपुण्यं वर्तते इति कृत्वा वीणाश्रिता वञ्चना अस्माभिः कृता पूर्वं प्रस्तुतमेव यामि भवता पूर्वं भवद्भिः यत् कृतं तदेव मयापि कृतं नैवापराधो मम इति वदति भोः योगन्धरायण यदग्निसाक्षिकं महासेनस्य दुहितरं शिष्यां प्रतिगृह्य अदत्तापनेन कृतं युक्तेयं भोः तस्करवृत्तिः इति भरतरोहकः पृच्छति इयं भवतः शिष्या इति शिष्यारूपेण वासवदत्ता दत्ता तां दुहितरं शिष्यां प्रतिगृह्य अदत्त अपनयनं यद् दत्तं यदि सा दत्ता स्यात् वधूरूपेण सा नेतव्या अदत्त अपनयनं कृतं तादृशं कर्म कृतं युक्तेयं भोः तस्करवृत्तिः तस्करः चोरः चोरवृत्तिः किं युज्यते तव एवं कृतं खलु इति पृच्छति मा भवान् एवं विवाहः खल्वेषस्वामिनः यदा सा शिष्यारूपेण दत्ता स एव विवाहः गान्धर्वविवाहः सः भारतानां कुले जातो वत्सानाम् अर्जितः पतिः अकृत्वा दारनिर्देशम् उपदेशं करिष्यति तादृशदारत्वेन स्वीकारादेव सः तादृशीं शिक्षां सः दत्तवान् तादृशम् उपदेशं कृतवान् अन्यथा सः न अकरिष्यत् अतः सा तेन गृहीता एव तदा काञ्चुकीयः तत्र आगत्य महासेनस्य सन्देशं श्रावयति यौगन्धरायणाय अंगारवती अतीव दुःखिता आसीत् अंगारवती रोदितुं प्रवृत्ता तदा महासेनः स्वयं गत्वा वदति गान्धर्वविवाहः क्षत्रियाणां सम्मतः अतः पुत्र्याः विवाहस्य काले सन्तोषः कर्तव्यः किं रोदिषि अतः तत्र कथ्यते चित्रपलकस्थयोः विवाहः अत्र क्रियताम् तौ गतौ किन्तु तयोः चित्रद्वयं लेखयित्वा तयोः विवाहः क्रियताम् श्रीनिवासकल्याणम् इति क्रियते तत्र विग्रहयोः विवाहः प्रवर्तते खलु तथा एषा वासवदत्ता अयम् उदयनः इति कृत्वा तथैव करिष्यामः इति अतः इदानीं तादृशविवाहार्थं प्रद्योतस्य राजसौधे सर्वः सम्भारः कृतः सः सिद्धः वर्तते अतः एतादृश सम्बन्धे काञ्चुकीयः महासेनस्य सन्देशं वदति कारणैर्बहुभिर्युक्तैः कामं नापकृतं त्वया
गुणेषु न तु मे द्वेषः भृङ्गारः प्रतिगृह्यताम्। गुणेषु मे दोषः नास्ति। त्वं श्रेष्ठः मन्त्री, स्वस्वामिनः रक्षाय एतत् सर्वं कृतवान्। अतः कारणैः बहुभिः युक्तैः त्वया न अपकृतम्, अस्माकम् अपकारः न कृतः, उपकारः एव कृतः। गुणेषु न तु मे द्वेषः भृङ्गारः प्रतिगृह्यताम्। तत्र विवाहवेलायां यः सखा वर्तते, यः प्रियः वर्तते, तादृशाय उपहारः दातव्यः। तादृश उपहारदानपात्रस्य भृङ्गारः इति नाम। भृङ्गारः इति विशिष्टं पात्रं। तत्र उपहारं न उपाहारम्, उपहारं तत्र निक्षिप्य प्रेषयन्ति। एतादृशः भृङ्गारः मया प्रेषितः, योगन्धरायण स्वीकुरुष्व इति महासेनः भृङ्गारं प्रेषितवान्। भृङ्गारः प्रतिगृह्यताम्। तदा योगन्धरायणः चिन्तयति, गृहा न निर्वान्ति मया प्रदीपिताः, तथैव तावद् हृदयानि मन्त्रिणाम्, इयन्तु पूजा मम दण्डधारिणः, कृतापराधस्य हि सत्कृतिर्वधः। राजधान्याम् उज्जयिन्यां नलागिरेः गजस्य अन्येषां गजानां च उद्रिक्तता भवतु इति बहूनि गृहाणि अग्निसात् कृतानि अनेन योगन्धरायणेन। धूमः यदा आगच्छति तदा भयं भवति गजानाम्, अतः यत्र क्वापि धावन्ति। तस्मिन् समये उदयनस्य पलायनं सुलभम् इति कृत्वा एतत् सर्वं कृतं। मया प्रदीपितानि गृहाणि इदानीमपि दह्यन्ते एव, दह्यमानानि सन्ति। न केवलं गृहाणि, मन्त्रिणां हृदयान्यपि दह्यन्ते इदानीमपि। एतादृशसमये एव अयं राजा मह्यं भृङ्गारं प्रेषितवान्। अहम् अपराधी एतस्य नगरस्य दृष्ट्या, कृतापराधस्य सत्कारः वधसमानः। मया अपराधः कृतः इति ज्ञानं वर्तते, तैः सत्कारः क्रियते चेत् तादृशमेव दुःखं मम भवति इति वदति। तदा भरतरोहकः वदति, को नु खल्वेष सहसा प्रासादाग्रात् निःसृतः, शेनपक्षिभिरावृष्टा कुररीणामिव ध्वनि, स्त्रीजनेनाद्य सहसा प्रहर्ष व्याकुलक्रमा, क्रियते मंगलाकीर्णा सबाष्प कौतुकक्रिया। विवाह वेलायां हस्ते कङ्कणबन्धनं वर्तते खलु, तस्य कौतुकक्रिया इति नाम। यद्यपि कौतुकम् इत्यस्य कुतूहलम् इति अन्यः अर्थः वर्तते, किन्तु कौतुकबन्धनम् इत्यस्य तादृशविवाहकङ्कणबन्धनम् इति अर्थः। तत्र कौतुकबन्धनक्रिया प्रवर्तते। उदयन वासवदत्तोदयनयोः विवाहस्य चित्रगतयोः विवाहस्य कौतुकबन्धनम् इदानीं प्रवर्तते। अतः महान् शब्दः श्रूयते। अतः सन्तोषेण एतत् स्वीकर्तव्यं भवता। अतः वदति योगन्धरायणः, एवं सम्बन्धं मन्यते महासेनः। सम्बन्धः विवाहसम्बन्धः एवम् अभ्युपगच्छति। उदयनः जामाता इति सन्तोषेण दुहितरं प्रेषितवान् इति भावयति इति ज्ञात्वा तस्यापि मनसि सर्वा चिन्ता अपगच्छति। अतः एवं सम्बन्धं मन्यते महासेनः, तेन च आनीयतां भृङ्गारः स्वीकरिष्यामि इति।
तथा बृंगार स्वीकार रूपेण इदं नाटकं समाप्तं भविष्यति। ततः भरत वाक्यं तत्र श्रूयते। भवन्त्वरजसो गावः परचक्रं प्रशाम्यतु इमामपि महीं कृत्स्नां राजसिंहः प्रशास्तु नः। एतावता प्रतिज्ञायोगन्धायनस्य विषये उपन्यासः इदानीं समाप्यते। आगामिनि वासरे अस्य उत्तरभागः स्वप्नवासवदत्तं। तस्य स्वप्नवासवदत्तस्य विषये वयं वक्तुं प्रयत्नं करिष्यामः। भवद्भ्यः सर्वेभ्यः शुभं भूयात्।